सहस्रशीरुषा पुरुषः सहस्राक्षसहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथो जायादश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौ दयेत्पुरुषः पादोस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानसने अभि तस्मात् विराजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञपतन्वता वसन्त अस्यासीताज्यम् ग्रीष्म इत्थः शरद्धभिः सप्तस्य सन्परिधयः त्रिः सप्त समिधः कृताः देवायज्ञन्तम् भानाः अबध्वन् पुरुषम् पशुम् तै यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संहृतं वृषधाज्यम् पशुगस्तागश्चक्रेवाजव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रचस्वमानिजज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादस्व अजायन्त एके च भजाततः गावो हजज्ञिरे तस्मात् तस्माज्जात अजावजः यत्पुरुषं यदधुः कदिधाव्यकल्पयन् मुखं किमस्य कौ बाहो कावोरोपादावुच्यते ब्राह्मण अस्य मुखमासीत् बाहुराजन्यकृतः उरोतदस्य जद्वेष्यः पद्भ्यागं शूद्र अजायत चन्द्रमा मनसो जातः चक्षः सूर्यो अजायत
मुखाजिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् शेष्णाज्ञः समभत्तत पद्भ्याम् भूमिर्दिशस्रोत्रात् तथा लोकानम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पादे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिमदनुजदास्ते धाता पुरस्ताज्ञमुदा जहार चक्रप्रविद्वान् प्रदिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अघ्यः सम्भूतः पृथिव्येन साच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति जानो मरीचीनाम् पदमिच्छन्ति भेदसः यो देवेभ्य आदमति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचम् ब्राह्मम् जनयन्तः देव अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देव असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टम् मनिषाणा अमुम् मनिषाणा सर्वम् मनिषाणा सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् प्रभुम् विश्वतः परमम् नित्यम् विश्वम् नारायणगोहरम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगो शाश्वतगो शिवमच्युताम्
नारायणं महात्मेयं विश्वात्मानं परायणं नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चित् जगद्यस्मिन् दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कवितो समुद्रेन्द्रं विश्वसम्भुवम् पद्मकोशप्रदेकाशको हृदयं च यथो मुखम् अथो निश्चाविदस्यान्तु नाभ्यामुपरि तिष्ठति हृदयं तद्विजानीयात् विश्वस्यागतनं महत् सन्ततकोशिलाभिस्तुलं भत्यागोशसन्निभाम् तस्यान्ते सुषिरको सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाख्यर्विश्वतो मुखः स्वग्रभद्विभयं तिष्ठन्नाहारमचरः कविः सन्तापयति स्वन्देहमापाततलमस्तकम् तस्य मध्ये वह्निशिखा अनेयोऽध्वा व्यवस्थितः नीलतो गतमध्यस्था विद्युल्लेखेव भास्वर नीवानसुगमत्तन्वे पीताभास्यात्तनोपमा तस्याशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्मा स शिवस्येन्द्रस्वाक्षरः परमस्वरात् श्रुतगो सत्यं परं ब्रह्मपुरुषं दृष्टपिङ्गलम् ओध्वरदं विरूपाक्षं विश्वरूपाय वै नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णात्मकं वेद्यानि प्रवाचं यः पार्थिवानि विभमे रजागोऽसि यो अस्कभायदुत्तरगोऽसधस्थं विचक्रमाणस्त्रेधोरुघायो विष्णो रलाटमसि विष्णो पृष्ठमसि विष्णो चत्रेस्थो विष्णोऽस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपाथो अस्य नरो यत्र देभजभो वदन्ति पुरक्रमस्य स हि बन्धुरुत्था विष्णो पदे परमे मध्व उत्सह प्रदद्विष्णुस्तवते भीत्याय मृगान भीमः कुचरो गिरिष्ठाः यश्चारिषत्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा परमात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वम् परमस्य विच्छे विचक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्मनुषे च सस्यल् ध्रुवास अस्य केन योजना सह पुरक्षितिजो सुजनिमाचकार च
त्रद्देव पृथिवीमेष एताम् विचक्रमे सतत्य सम्महित्वा प्रविष्णुरस्तु तपसस्तवीजान् त्रैषज्ञस्य स्थविरस्य नाम अतो देव अवन्तु नागतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदम् विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुंसुरे तेनि पदा विचक्रमे विष्णुर्गोपादाभ्यः तथा धर्माणि धारयन् विष्णाः कर्माणि पश्य जगत व्रतानि पस्पशे इन्द्रस्य यज्ञः सखा तद्विष्णा परमम् पदजो सदा पश्यन्ति सूरजः दिवेव चक्षुरा तथा तद्विप्रासो विपन्यवो जागृवागो सत्समिन्धते विष्णार्यत्परमम् पदम् हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदमहावह ताम् महावह जातवेद लक्ष्मीमनवगामिनी यस्याम् हिरण्यम् विन्दे गङ्गामस्त्वम् पुरुषाणः अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपक्वजे श्रीर्मा देवेद्युषताम् काम् स्वास्मिताम् हिरण्यप्राकारा भाद्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवन्नाम् स्वामिह बह्वजे श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनी मे शरणमहम् प्रपद्ये लक्ष्मीर्मेनस्यताम् त्वाम् वृणे य एवम् वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्यावर्णान्तरिक्षम् महित्वा उपस्थेते देव्यदिते ग्विमह्नादमन्नात् जायादधे आयङ्गा पृश्निरक्रमेदसदन्मातरम् पुनः पितरम् च प्रजम् सुमः त्रिगुंशद्धामविराजति वाक्पतङ्गायशिश्रिये प्रत्यस्य वहज्जुभिः अस्य प्राणादपानद्यन्द्रश्चरतिरोचना यक्षन्महिषः सुमः यत्त्वा क्रुद्धः परोपमन्युनायदवत्या सुकल्पमग्ने तत्तव पुनस्त्वाद्येपयामसि यत्ते मन्युपराप्तस्य पृथिवी मनुदध्वसे
Aditya Vishvetat Deva Vasavastya Samabharal. Medine Devi Vasundhara Syat Vasudha Devi Vasave Brahmavarchasapitrunam Sratran Chakshurmanah Devi Hiranya Garbhini Devi Prasodare Sadane Satyajane Sita Samudravate Savitri Hano Devi Mahjani Mahadharane Mahavyadhistha Sunde Sunde Yajne Yajne Vibhishani Indrapatne Dhyapine Surasita Iha Vajumati Jarasajane Sriyandharaja Satyandho Parimedine Swaparidhatyangaya Vishnu Patnim Mahim Devim Madhavim Madhavapriyam Lakshmim Priyasakhim Devim Namam Yachyuta Vallabham Dhanadharaye Vidmahe Sarva Siddhi Chathimahe Tannadharam Prachodayat Dhanadharaye Vidmahe Sarva Siddhi Chathimahe Tannadharam Prachodayat Srumvandya Svodam Amrutasya Gopam Punyamasya Upasruno Bhivajam Mahim Devim Vishnu Patne Majaryam Pratiji Menagum Havishaja Jamaha Tretha Vishnu Narukhajo Vichakrame Mahim Devam Prithivi Mantariksham Tachronai Disrava Icchamana Punyak-dvastra-gaṅkya-jamāna-yakrunvati Grunāhi Ghrutamate-samitarādhipatye Pajasvati-randhirāsāno-astu Dhruvādhisam Vishnu-patnya-gho-dhāsce-sa-dhāsa-ha-so-ya-manotā Bruhaspatim Madarishvata Vajasandhu Vanamata Abhinodrunandu Vishtambho Divadharuna Prathivya Asyesana Jagato Vishnu Patni Channa Mitrasyam Varunaha Channa Bhavatvarjama Channa Indra Brihaspatihi Channa Vishnururukramaha Nama Brahmane Namaste Vayo Tvameva Pratyaksham Brahmasi Tvameva Pratyaksham Brahma Vadishyami Ratam Vadishyami, Satyam Vadishyami, Tanmamavadu, Tatvaktaramavadu, Avatumam, Avatubhaktaram, Om Shanti Shanti Shanti, Channa Mitrasyam Varunaha, Channa Bhavatvarjama Channa Indra Brihaspatihi Channa Vishnururukramaha Namo Brahmane Namaste Vayo
त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् श्रुतमवादिशम् सत्यमवादिशम् तन्मावावेद तद्भक्तारमावेद आभेन्मा आवेद्भक्तारम् ॐ शान्ति शान्ति शान्तिः सहनाभवतु सहनभुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो भाचया चोदिताया चानुदिता तस्य भाचे नमो नमो भाचे नमो भाचस्पतये नम ऋषिभ्यो मन्त्रगद्भ्यो मन्त्रपतिभ्यो मामार्षय मन्त्रगतो मन्त्रपतयः परा दुर्मा ऋषेन्मन्त्रगतो मन्त्रपते परादा वैश्वदेवी वाचमुद्यासगो शिवामदस्ता जुष्टान् देवेभ्यश्चर्म भेद्यश्चर्म पृथिवी शर्म विश्वमिदम् जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापते भूतम् वदिष्ये भुवनम् वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यम् वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणम् मे प्रजाये पशूनाम् भूजादुपस्तरणमहम् प्रजाये पशूनाम् भूजा सम्प्राणापानो मृत्योर्मापादम् प्राणापानो मधुमनिष्ठे मधुजनिष्ठे मधुवक्ष्यामि मधुव्रजिष्यामि मधुमते देवेभ्यो वाचमुद्यासगौ शुश्रूषेण्या मनुष्येभ्यस्तम् वा देवाहवन्तु स्वभाये पितरनुमदन्तु ॐ शान्ति शान्ति शान्तिः तच्छञ्जोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिघातु भेषजम् शन्न अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शन्नो वानप्पवदाम् मातरिश्वासन्नस्तपदु सूर्यः अहनिशम्भवन्तु नश्च गौरात्र्यप्रतिधीयताम् समुषाणो यच्छतु समाधित्यौदेतु नः शिवानश्चन्तमा भव सुमृढीका सरस्वती मा देव्यामसन्दृशे इडा शिवास्त्वशिवास्तु मध्वास्तु मन्तो भूयास्त्ममावास्तु सिक्ष्मक्यभास्तु स भूयास्मान् द्वेष्टिकम् च भयम् दुष्मः प्रतिष्ठासु प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाच्छिस्मक्य प्रतिष्ठस्य भूया योऽस्मान् द्वेष्टियम् च भजम् विष्मः आवादवाहि भेषजम् विवादवाहि यद्यपः त्वगो हि विश्वभेषजो देवानाम् दूत ईयसे द्वाभिमौ वादौ वाद आसिन्धरापधावतः
दक्षम् मे अन्य आवातु पधान्यो वातु यत्रपः यतदो वातते गृहे मृतस्य निधिर्हितः ततो नोधेः जीवसे ततो नोधेः भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मजो भोर्नो हृदे प्रणायोगौषितारिषत् इन्द्रस्य गृहोचितम् वा प्रपद्ये स कुस्या स्वः सहजन् मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये भाजम् प्रपद्येन देवताम् प्रपद्ये स्मानमाघनम् प्रपद्ये प्रजापते ब्रह्मकोशम् ब्रह्म प्रपद्यवोम् प्रपद्ये अन्तरिक्षम् अकुर्वन्तरम् बृहदग्नजः पर्वताश्च यथावादस्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्योर्मा पादम् प्राणापानौ मामाहाशिष्टम् मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियम् दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरस्विनासौ भगेभिः तन्नो मित्रो वरुणो मामहम् धामदिसिन्धु पृथिवी उदज्जौ कजानश्चित्र आभुवधूते सदा वृधः सखा कजा सचिष्ठया भृता कस्त्वा सत्यो मदाधाम् मगोहिष्ठो मत्सदन्धसः दृढायुदारुदेवस अभीषुणस्सखी नाम पिता च दृढा शतम् भवास्योतिभिः पयस्वपन्ना उपसे दुरिन्द्रम् प्रियमेधार्णजो नाधमानाः अबध्वान्तमोर्नुहि बोधिदक्षर्ममध्यस्मान्निधदेव बद्धान् शन्नो देवीरभिष्टज आपो भवन्तु पीतये संयोरभिश्रवन्तु नः ईशानापार्याणाम् क्षयन्तेश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूया सुर्योऽस्माम् द्वेष्टिकम् च भजम् विस्मः आपोहिष्ठामजो भुवस्तान ओर्जेत धातन महेरिणा गचक्षसे गोमशिवतमोरसस्तस्य भाजयते हनः उशतीरिव भातरः तस्मा अरङ्गवाम भोजस्य क्षजा गजन्वथा आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुजगो समयतु अन्तरिक्षगो शान्तम् तद्वायुना शान्तम् तन्मे शान्तगो सुजगो समयतु यो शान्ता साधित्येन शान्ता सा मे शान्ता सुजगो समयतु पृथिवी शान्तिरन्तरिक्षगो शान्त्यो शान्त्यग्निशान्तिरवान्तरदिशा शान्तिरग्निश्शान्तिर्भाजुश्चान्तिराजित्यश्चान्तिश्चन्द्रभाश्चान्तिर्नक्षत्राणि शान्तिरापश्चान्तिरोषधजश्चान्तिर्वनस्पतजश्चान्तिर्गौश्चान्तिरजा शान्तिरस्वशान्तिर्पुरुषशान्तिर्ब्रह्मशान्तिर्ब्राह्मणशान्तिश्शान्तिरेव शान्तिश्शान्तिर्मे अस्तु शान्तिः तजाहजो शान्त्या सर्वशान्त्या मह्यम् द्विपदे चतुष्पदे च शान्तिम् करोभि शान्तिर्मे अस्तु शान्तिः ये हस्येश्च क्रियेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चेतानि मोत्ते
తిష్టంతమనాష్టక్రీశ్చతుర్దిశ్చతపో మేధా ప్రతిష్టా శ్రద్ధా సత్యం ధర్మశ్చైతాని మామాహాశిషు ఉదాయుషా స్వాయుషో దోషధీనా గౌరసేనోత్పర్జన్యస్య సుష్మేణోదస్థామమృతాగో అను తచ్చక్షుర్దేవహితం పురస్తాత్ శుక్రముచ్చరతే పశ్యేమ శరదశ్చతం దీవేమ శరదశ్చతం నందామ శరదశ్చతం మాదామ శరదశ్చతం భవామ శరదశ్చతగో శృణవామ శరదశ్చతం ప్రబ్రవామ శరదశ్చతమీతాస్యామ శరదశ్చతం జోక్ష సూర్యం దృశే యముదగాన్ మహతోర్ణవాద్విభ్రాజమానః శరీరస్య మధ్యాత్ సమావిషభో లోహితాక్ష సూర్యో విపశ్చిన్మనసా పునాదు బ్రహ్మణశ్చోతన్యసి బ్రహ్మణ ఆనేస్థ బ్రహ్మణ ఆవపనమసి ధారితేయం పృథివీ బ్రహ్మణా మహీ ధారితమేనేన మహదంతరిక్షం దివం దాధార పృథివీ గౌసదేవాహం వేద తదహం ధారజాణి మామద్వేదోధివిశ్రసత మేధామనీషే మా విసతాగో సమీచే భూతస్య భవ్యస్యావరుధ్యే సర్వమాయురజాని సర్వమాయురజాని ఆభిర్గేర్భిర్యదతన ఓనమాప్యాయజ హరిభో వర్ధమానః యదాస్తోతృభ్యో మహి గోత్రారుజాసి భూయిష్ఠభాజో అధదే శ్యామా బ్రహ్మ ప్రావాజిష్మతన్నో మహా